ఏడుకొండలవాడ వెంకటరమణ గోవింద ఓం ధ్రువంతే రాజా వరుణో ధ్రువం దేవో బృహస్పతిః ధ్రువంత ఇంద్రశ్చాగ్నిశ్చరాష్ట్రం ధారయతాం ధ్రువం ఓం ధ్రువం ధ్రువేణ హవిషా తస్మై దేవాధిబ్రువన్ అయం చ బ్రహ్మణస్పతిః ఓం ధ్రువంతే రాజా వరుణో ధ్రువం దేవో బృహస్పతిః ధ్రువంత ఇంద్రశ్చాగ్నిశ్చరాష్ట్రం ధారయతాం ధ్రువం ఏడుకొండలవాడ వెంకటరమణ గోవింద మంగళసూత్ర మాంగళ్య దేవతాయై శ్రీ నమః ఆవాహయామి प्रणाम स्वागत प्रतिमस्तापनाभिगणमुद्रा प्रदर्श्य हृदयान् हृदये स्वाहा शिखाय विद्रगविदायं नेत्राभ्यमिदास्त्राय पडु हृदयाय नमः ओम श्राम हृदयान् हृदये हृदये स्वाहा श्रूं शिखाय विद्रं श्रीं कविदायं श्रौं नेत्राभ्यमिदास्त्राय पडु पद्मावनमानमुद्रां प्रदर्शयेत् ओम मांगल्य देवतायै श्रियै नमः हस्तयोः अर्घ्यं समर्पयामि पादयोः पाद्यं समर्पयामि मुखे आचमनीयं समर्पयामि औपचारिकेन स्नानं समर्पयामि ओम अपोहिष्टामयो भवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वश्यपतमोरधस्तस्य भाजगदेहनः उचितीर्वमादरः तस्मारङ्गमामभोयस्य यजिन्वथ आपो जनयथा जनः स्नानं समर्पयामि स्नानानन्तरं शुद्धाचमनीयं समर्पयामि प्लोतवस्त्रं समर्पयामि प्लोतवस्त्रार्थं पुष्पाणि समर्पयामि ओम युवं वस्त्राणि बेभसावसाधि वर्च्छिद्रामन्तो हदर्गाः अवादृतमन्त्रदान विश्वाहारुकेन मित्र वरुणासुकेधे वस्त्रयुग्मं समर्पयामि ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ऊर्ध्वपुण्ड्रान् धारयामि ओम यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत् सहजं प्रस्तात् आयुष्यमग्रिमृतमञ्जुभ्रं यज्ञोपवीतं परमस्तु तेजः यज्ञोपवीतार्थं अक्षतानि पुष्पाणि समर्पयामि ओम गन्धद्वारां निराधरशां नित्यपुष्टाङ्गरेशिनीं ईश्वरीं सर्वभूतानां तामिहोपक्वये श्रियं सुगन्धपरिमलार्थं दिव्यश्रीचन्दनं समर्पयामि हरिद्राचूर्णं समर्पयामि कुङ्कुमादिपरिमलद्रव्याणि समर्पयामि अथा पुष्पैः पूजयामि महालक्ष्मी नमः అని అనుకుంటూ ఉండండి అమ్మ ఓం